श्रीमद्भागवतम् ऐन्दवद् स्कन्दं 17வது अध्यायम्। अथ सप्तदशोऽध्यायः। श्रीशुक उवाच। तत्र भगवता साक्षात् यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्कुष्टनख निर्भिन्नोर्ध्वाण्डकटः विवरेणान्तः प्रविष्टा या बाह्यजलधारा तच्चरणपङ्कजावने जानारुण किञ्जल्कोपरजिता किल जगद कमलापहोपस्पर्शनामला साक्षात् भगवत्पतीत्यनुपलक्षितवचो अभिधीयमानाति महता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः यत्र ह वाव वीरव्रत औत्थानपादिः परमभागवतोऽस्मत् कुलदेवता चरणारविन्दोतकमिति यामनुसवन मुत्कृष्य मान भगवद्भक्ति योगेन दृढं ग्लित्यमानान्तर्हृदय औत्कण्ठ्य विवशामीलितलोचन युगलकुड्मल विगलितामल बाष्पकलयाभि व्यज्यमानरोमपुलक कुलकोऽधुनापि परमादरेण शिरसा बिभर्ति। ततः सप्त ऋषयस्तत्प्रभावाभिज्ञा यां ननु तपसा आत्यन्तिके सिद्धिरेतावती भगवती सर्वात्मनि वासुदेवे अणुपरदभक्तियोग लाभेनैवोपेक्षितान्यार्थात्मकदयो मुक्तिमिवागतां मुमुक्षव इव सबहुमानमद्यापि जडाजूडेरुद्वहन्ति। ततो अनेकसहस्रकोटि विमानानिकसङ्कुलदेवयाने नाव तरन्तीन्दुमण्डल मावार्य ब्रह्म सदेन निपतति। तत्र चतुर्धा भिद्यमाना चतुर्भिर्नामभिश्चतुर्थी शमभिष्पन्दन्ति नदनदी पतिमेवाभिनिविशति सीतालकनन्दा चक्षुर्भदत्रेति। सीता तु ब्रह्मसत नात्केसरचलादि गिरिशिखरेभ्यो अधोदः प्रस्रवन्ति गन्धमादनमूर्धसु पतित्वान्तरेण भद्राश्ववर्षं प्राच्यां दिशि क्षारासमुद्रम् अभिप्रविशति। एवं माल्यवच्चिकरान् निष्पतन्ति ततोऽनुपरतवेगा केतुमालमभिचक्षु प्रतीच्यां दिशि सरित्पतिं प्रविशति। भद्रा चोत्तरतो मेरुशिरसो निपतिता गिरिशिखरात् गिरिशिखरमधिहाय शृङ्गवतः शृङ्गादवस्यन्दमाना उत्तरांस्तु कुरुनभीत उदीच्यां दिशि जलतिम् अभिप्रविशति। तथैवालकनन्दा दक्षिणेन ब्रह्म सदनाद्बहुति गिरिकूटान्त्यतिक्रम्य हेमकूटाद्दैम कूटान्त्यतिरभ्यस तररंहसा लुटयन्ति भारतमभिवर्षं दक्षिणस्यां दिशि जलधिमपि प्रविशति यस्यां स्नानार्थं चागच्छतः पुंस पदे पदेष्वमेध राजसूयादीनां फलं न दुर्लभमिति। अन्ये च नदा नद्यश्च वर्षे वर्षे सन्ति बहुशो मेर्वादिगिरिदुहितरः शतशः। तत्रापि भारतमेव वर्षं कर्मक्षेत्रम् अन्यान्यश्च वर्षाणि स्वर्गिणां
पुण्यशेषोप भोगस्थानानि भौमानि स्वर्गपदानि व्यपतिशन्ति येषु पुरुषाणाम् आयुधपुरुषायुर्वर्षाणां देवकल्पानां नागायुधप्राणानां वज्रसंघननबल वयोमोधप्रमुदित महासौरतमिथुनव्यवाया पवर्ग वर्षधृतैक गर्भकलत्राणां तत्र तु त्रेतायुगसमः कालो वर्तते यत्र ह देवपतयः स्वैः स्वैर्गणनायकैर्विहित महार्हणाः सर्वर्तुकुसुम स्तबगफल किशलयश्रिया आनम्यमान विदफलताविदबिबि रूपशुम्भमानः रुचिरकाननाश्रमायतन वर्षगिरिद्रोणीषु तथा चामलजलाशयेषु विकचविविदनव वनरुहामोदमुदि तराजहंस जलकुक्कुट कारण्डवासारस चक्रवाकादिभिर्मधु करनिकराकृति विरूपकूजितेषु जलक्रीडादिभिर्विचित्र विनोदैः सुललितसुरसुन्दरीणां कामकलिल विलासहास लीलावलोका कृष्णमनोदृष्टयः स्वैरं विहरन्ति नवस्वपि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तदनुग्रहायात्मतत्त्व व्यूहेनात्मनाद्यापि संनिधीयते इलावृते तु भगवान् भव एक एव पुमान ह्यन्यस्तत्रापरो निर्विशति भवान्याः शापनिमित्तन्यो यत्प्रवेक्ष्यतः स्त्री भावस्तत्पश्चाद् वक्ष्यामि भवानीनाथैः श्रीघणार्बुदसहस्रैः वरुध्यमानो भगवतश्चतुर्मूर्ते महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षण संज्ञामात्म समाधिरूपेण संनिधाप्यै तदभिकृण्वन् भव उपधावति। श्रीभगवानुवाच ॐ नमो भगवते महापुरुषाय सर्वगुण संख्यानाय नन्दाय व्यक्ताय नमः इति भजे भजन् यारणपादपङ्कजं भगस्य कृष्णस्य परम्परायणं भक्तेश्वलं भावितभूतभावनं भवापहं त्वां भवभावमेश्वरं न यस्य माया गुणचित्तवृत्तिभिर्निरीक्षतो ह्यन्वपि दृष्टिरज्यते ईशे यथा नोचितमन्युरं हसां कस्तं न मन्येत जिगीषुरात्मनः असदृशो यप्रतिपादि मायया क्षीभेव मध्वासवताम्रलोचनः न नागवद्वोर्हन ईशिरो क्रिया यत्पादयो स्पर्शनदर्शितेन्द्रियाः यमाहुरस्य स्थितिजन्म संयमं त्रिभिर्विहीनं यमनत्तं ऋषयः न वेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु यस्याद आसीत् गुणविग्रहो महान् विज्ञानधिष्ण्यो भगवान् जक्किल यत्सम्भवोऽहं त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एते वयं यस्य वशे महात्मनः स्थिता शकुन्ता इव शूद्रयन्त्रिताः महानहं वैकृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदम् यन्निर्मितां कर्ह्यपि कर्मपर्वणिं
मायां जनोऽयं गुणसर्गमोहितः न वेदनिस्तारणयोगमज्ञसा तस्मै नमस्ते विलयोदयात्मने इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे सप्तदशोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।